पंचदश दिनाङ्कः अस्माकं स्वतन्त्रता दिवसः। अद्य भारतदेशस्य 80तमः स्वतन्त्रता दिवसः अस्ति। सर्वप्रथमं सर्वेभ्यः भारतीय स्वतन्त्रता दिवसस्य शुभेच्छाः। नवदशशताधिकसप्तचत्वारिंशत्तमे वर्षे अगस्त मासस्य 15तमे दिनाङ्के अस्माकं देशः स्वतन्त्रः अभवत्। स्वतन्त्रताप्राप्तिपूर्वम् अस्माकं देशः आङ्ग्लशासनम् आसीत्। नैकानां स्वातन्त्र्यवीराणां प्रयत्ने त्यागे च अस्माकं देशः स्वतन्त्रः अभवत्। अस्मिन् दिवसे सर्वे भारतीयाः स्वातन्त्र्यवीरान् तेषां त्यागान् च स्मरन्ति। एतेन उत्सवेन देशभक्तिः वर्धते। अद्य वयं भारतदेशं कर्तुं सङ्कल्पं कुर्मः। जयतु भारतदेशः। हरि ओम्।